श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देवे च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। पञ्चदश सर्गः। पञ्चदश सर्गः। सीतोपलम्भः। सीतोपलम्भः। सवीक्षमाणस्तत्रस्थो सवीक्षमाणस्तत्रस्थो मार्गमाणश्च मैथिलीं। मार्गमाणश्च मैथिलीं। सवीक्षमाणस्तत्रस्थो सवीक्षमाणस्तत्रस्थो मार्गमाणश्च मैथिलीं। मार्गमाणश्च मैथिलीम्। अवेक्षमाणश्च महीम्। अवेक्षमाणश्च महीम्। सर्वां तामन्ववैक्षत। सर्वां तामन्ववैक्षत। अवेक्षमाणश्च महीम्। अवेक्षमाणश्च महीम्। सर्वां तामन्ववैक्षत। सर्वां तामन्ववैक्षत। सवीक्षमाणस्तत्रस्थो मार्गमाणश्च मैथिलीम्। अवेक्षमाणश्च महीम्। सर्वां तामन्ववैक्षत। सन्तानकलताभिश्च सन्तानकलताभिश्च पादपैरुपशोभिताम्। पादपैरुपशोभिताम्। सन्तानकलताभिश्च सन्तानकलताभिश्च पादपैरुपशोभिताम्। पादपैरुपशोभिताम्। दिव्यगन्धरसोपेताम्। दिव्यगन्धरसोपेताम्। सर्वतः समलङ्कृताम्। सर्वतः समलङ्कृताम्। दिव्यगन्धरसोपेताम्। दिव्यगन्धरसोपेताम्। सर्वतः समलङ्कृताम्। सर्वतः समलङ्कृताम्। सन्तानकलताभिश्च पादपैरुपशोभिताम्। दिव्यगन्धरसोपेताम्। सर्वतः समलङ्कृताम्। तां सनन्दनसङ्काशाम्। तां सनन्दनसङ्काशाम्। मृगपक्षिभिरावृताम्। मृगपक्षिभिरावृताम्। तां सनन्दनसङ्काशाम्। तां सनन्दनसङ्काशाम्। मृगपक्षिभिरावृताम्। मृगपक्षिभिरावृताम्। हर्म्यप्रासादसम्बाधाम्। हर्म्यप्रासादसम्बाधाम्। कोकिलाकुलनिस्वनाम्। कोकिलाकुलनिस्वनाम्। हर्म्यप्रासादसम्बाधाम्। हर्म्यप्रासादसम्बाधाम्। कोकिलाकुलनिस्वनाम्। कोकिलाकुलनिस्वनाम्। तां सनन्दनसङ्काशाम्। मृगपक्षिभिरावृताम्। हर्म्यप्रासादसम्बाधाम्। कोकिलाकुलनिस्वनाम्। काञ्चनोत्पलपद्माभिः। काञ्चनोत्पलपद्माभिः। वापीभिरुपशोभिताम्। वापीभिरुपशोभिताम्। काञ्चनोत्पलपद्माभिः। काञ्चनोत्पलपद्माभिः। वापीभिरुपशोभिताम्। वापीभिरुपशोभिताम्। बह्वासनकुथोपेताम्। बह्वासनकुतोपेताम्। बहुभूमिगृहायुताम्। बहुभूमिगृहायुताम्। बह्वासनकुथोपेताम्। बह्वासनकुतोपेताम्। बहुभूमिगृहायुताम्। बहुभूमिगृहायुताम्। काञ्चनोत्पलपद्माभिः। वापीभिरुपशोभिताम्। बह्वासनकुतोपेताम्। बहुभूमिगृहायुताम्। सर्वर्तुकुसुमैरम्याम्। सर्वर्तुकुसुमैरम्याम्। फलवद्भिश्च पादपैः। फलवद्भिश्च पादपैः। सर्वर्तुकुसुमैरम्याम्। सर्वर्तुकुसुमैरम्याम्। फलवद्भिश्च पादपैः। फलवद्भिश्च पादपैः। पुष्पितानामशोकानाम्। पुष्पितानामशोकानाम्। श्रिया सूर्योदयप्रभाम्। श्रिया
सूर्योदयप्रभाम् पुष्पितानामशोकानां पुष्पितानामशोकानाम् श्रिया सूर्योदयप्रभां श्रिया सूर्योदयप्रभाम् सर्वर्तुकुसुमैरम्याम् फलवद्भिश्चपादपैः पुष्पितानामशोकानाम् श्रिया सूर्योदयप्रभाम् प्रदीप्तामिव तत्रस्थो प्रदीप्तामिव तत्रस्थो मारुतिः समुदैक्षत मारुतिः समुदैक्षत प्रदीप्तामिव तत्रस्थो प्रदीप्तामिव तत्रस्थो मारुतिः समुदैक्षत मारुतिः समुदैक्षत निष्पत्रशाखां विहगैः निष्पत्रशाखां विहगैः क्रियमाणामिवासकृत् क्रियमाणामिवासकृत् निष्पत्रशाखां विहगैः निष्पत्रशाखां विहगैः क्रियमाणामिवासकृत् क्रियमाणामिवासकृत् प्रदीप्तामिव तत्रस्थो मारुतिः समुदैक्षत निष्पत्रशाखां विहगैः क्रियमाणामिवासकृत् विनिष्पतद्भिशतशः विनिष्पतद्विशतशः चित्रैः पुष्पावतंसकैः चित्रैः पुष्पावतंसकैः विनिष्पतद्भिशतशः विनिष्पतद्विशतशः चित्रैः पुष्पावतंसकैः चित्रैः पुष्पावतंसकैः अमूलपुष्पनिचितैः आमूलपुष्पनिचितैः अशोकैशोकनाशनैः अशोकैशोकनाशनैः अमूलपुष्पनिचितैः आमूलपुष्पनिचितैः अशोकैशोकनाशनैः अशोकैशोकनाशनैः निष्पतद्विशतशः चित्रैः पुष्पावतंसकैः अमूलपुष्पनिचितैः अशोकैशोकनाशनैः पुष्पभारातिभारैश्च पुष्पभारातिभारैश्च पृषद्भिरिव मेदिनीं स्पृशद्भिरिव मेदिनीम् पुष्पभारातिभारैश्च पुष्पभारातिभारैश्च स्पृशद्भिरिव मेदिनीं स्पृशद्भिरिव मेदिनीम् कर्णिकारै कुसुमितैः कर्णिकारैः कुसुमितैः किंशुकैश्च सुपुष्पितैः किंशुकैश्च सुपुष्पितैः कर्णिकारै कुसुमितैः कर्णिकारैः कुसुमितैः किंशुकैश्च सुपुष्पितैः किंशुकैश्च सुपुष्पितैः पुष्पभारातिभारैश्च स्पृशद्भिरिव मेदिनीम् कर्णिकारैः कुसुमितैः किंशुकैश्च सुपुष्पितैः सदेशप्रभया तेषां सदेशप्रभया तेषाम् प्रदीप्त इव सर्वतः प्रदीप्त इव सर्वतः सदेशप्रभया तेषां सदेशप्रभया तेषाम् प्रदीप्त इव सर्वतः प्रदीप्त इव सर्वतः पुन्नागा सप्तपर्णाश्च पुन्नागा सप्तपर्णाश्च चम्पकोद्दालकास्तथा चम्पकोद्दालकास्तथा पुन्नागा सप्तपर्णाश्च पुन्नागा सप्तपर्णाश्च चम्पकोद्दालकास्तथा चम्पकोद्दालकास्तथा सदेशप्रभया तेषाम् प्रदीप्त इव सर्वतः पुन्नागा सप्तपर्णाश्च चम्पकोद्दालकास्तथा विवृद्धमूला बहवः विवृद्धमूला बहवः शोभन्ते स्म सुपुष्पिताः शोभन्ते स्म सुपुष्पिताः विवृद्धमूला बहवः विवृद्धमूला बहवः शोभन्ते स्म सुपुष्पिताः शोभन्ते स्म सुपुष्पिताः शातकुम्भनिभा केचित् शातकुम्भनिभागे चेत् केचिदग्निशिखोपमाः केचिदग्निशिखोपमाः शातकुम्भनिभा केचित् शातकुम्भनिभागे चेत् केचिदग्निशिखोपमाः केचिदग्निशिखोपमाः विवृद्धमूला बहवः शोभन्ते स्म सुपुष्पिताः शातकुम्भनिभागे चेत्
केचिदग्निशिखोपमाः नीलाञ्जननिभा केचित् नीलाञ्जननिभा केचित् तत्राशोका सहस्रशः तत्राशोका सहस्रशः नीलाञ्जननिभा केचित् नीलाञ्जननिभा केचित् तत्राशोका सहस्रशः तत्राशोका सहस्रशः नन्दनं विविधोद्यानं नन्दनं विविधोद्यानं चित्रं चैत्ररथं यथा चित्रं चैत्ररथं यथा नन्दनं विविधोद्यानं नन्दनं विविधोद्यानं चित्रं चैत्ररथं यथा चित्रं चैत्ररथं यथा नीलाञ्जननिभा केचित् तत्राशोका सहस्रशः नन्दनं विविधोद्यानं चित्रं चैत्ररथं यथा अतिवृत्तमिवाचिन्त्यम् अतिवृत्तमिवाचिन्त्यं दिव्यं रम्यं श्रियावृतम् दिव्यं रम्यं श्रियावृतम् अतिवृत्तमिवाचिन्त्यम् अतिवृत्तमिवाचिन्त्यं दिव्यं रम्यं श्रियावृतम् दिव्यं रम्यं श्रियावृतम् द्वितीयमिव चाकाशम् द्वितीयमिव चाकाशम् पुष्पज्योतिर्गणायुतम् पुष्पज्योतिर्गणायुतम् द्वितीयमिव चाकाशम् द्वितीयमिव चाकाशम् पुष्पज्योतिर्गणायुतम् पुष्पज्योतिर्गणायुतम् अतिवृत्तमिवाचिन्त्यम् दिव्यं रम्यं श्रियावृतम् द्वितीयमिव चाकाशम् पुष्पज्योतिर्गणायुतम् पुष्परत्नशतैश्चित्रम् पुष्परत्नशतैश्चित्रम् पञ्चमं सागरं यथा पञ्चमं सागरं यथा पुष्परत्नशतैश्चित्रम् पुष्परत्नशतैश्चित्रम् पञ्चमं सागरं यथा पञ्चमं सागरं यथा सर्वत्तु पुष्पैर्निचितम् सर्वतो पुष्पैर्निचितम् पादपैर्मधुगन्धिभिः पादपैर्मधुगन्धिभिः सर्वत्तु पुष्पैर्निचितम् सर्वतो पुष्पैर्निचितम् पादपैर्मधुगन्धिभिः पादपैर्मधुगन्धिभिः पुष्परत्नशतैश्चित्रम् पञ्चमं सागरं यथा सर्वतो पुष्पैर्निचितम् पादपैर्मधुगन्धिभिः नानानिनादैरुद्यानम् नानानिनादैरुद्यानम् रम्यं मृगगणैर्द्विजैः रम्यं मृगगणैर्द्विजैः नानानिनादैरुद्यानम् नानानिनादैरुद्यानम् रम्यं मृगगणैर्द्विजैः रम्यं मृगगणैर्द्विजैः अनेकगन्धप्रवहम् अनेकगन्धप्रवहम् पुण्यगन्धं मनोरमम् पुण्यगन्धं मनोरमम् अनेकगन्धप्रवहम् अनेकगन्धप्रवहम् पुण्यगन्धं मनोरमम् पुण्यगन्धं मनोरमम् नानानिनादैरुद्यानम् रम्यं मृगगणैर्द्विजैः अनेकगन्धप्रवहम् पुण्यगन्धं मनोरमम् शैलेन्द्रमिव गन्धाढ्यम् शैलेन्द्रमिव गन्धाढ्यम् द्वितीयं गन्धमादनम् द्वितीयं गन्धमादनम् शैलेन्द्रमिव गन्धाढ्यम् शैलेन्द्रमिव गन्धाढ्यम् द्वितीयं गन्धमादनम् द्वितीयं गन्धमादनम् अशोकवनिकायां तु अशोकवनिकायां तु तस्यां वानरपुङ्गवः तस्यां वानरपुङ्गवः अशोकवनिकायां तु अशोकवनिकायां तु तस्यां वानरपुङ्गवः तस्यां वानरपुङ्गवः शैलेन्द्रमिव गन्धाढ्यम् द्वितीयं गन्धमादनम् अशोकवनिकायां तु तस्यां वानरपुङ्गवः सददर्शाविदूरस्थम् सददर्शाविदूरस्थम् चैत्यप्रासादमुच्छ्रितम् चैत्यप्रासादमुच्छ्रितम् सददर्शाविदूरस्थम् सददर्शाविदूरस्थम् चैत्यप्रासादमुच्छ्रितम् चैत्यप्रासादमुच्छ्रितम् मध्ये स्तम्भसहस्रेण मध्ये स्तम्भसहस्रेण स्थितं कैलासपाण्डवम्
कैलासपाण्डरम् स्थितं कैलासपाण्डरम् मध्ये स्तम्भसहस्रेण मध्ये स्तम्भसहस्रेण स्थितं कैलासपाण्डरम् स्थितं कैलासपाण्डरम् सददर्शाविदूरस्थं चैत्यप्रासादमुच्छ्रितं मध्ये स्तम्भसहस्रेण स्थितं कैलासपाण्डरम् प्रवालकृतसोपानम् प्रवालकृतसोपानम् तप्तकाञ्चनवेदिकम् तप्तकाञ्चनवेदिकम् प्रवालकृतसोपानम् प्रवालकृतसोपानम् तप्तकाञ्चनवेदिकम् तप्तकाञ्चनवेदिकम् मुष्णन्तमिव चक्षुंषि मुष्णन्तमिव चक्षुंषि द्योतमानमिव धिया द्योतमानमिव श्रिया मुष्णन्तमिव चक्षुंषि मुष्णन्तमिव चक्षुंषि द्योतमानमिव श्रिया द्योतमानमिव श्रिया प्रवालकृतसोपानम् तप्तकाञ्चनवेदिकम् मुष्णन्तमिव चक्षुंषि द्योतमानमिव श्रिया विमलं प्रांशुभावत्वात् विमलं प्रांशुभावत्वात् उल्लिखन्तमिवाम्बरम् उल्लिखन्तमिवाम्बरम् विमलं प्रांशुभावत्वात् विमलं प्रांशुभावत्वात् उल्लिखन्तमिवाम्बरम् उल्लिखन्तमिवाम्बरम् ततो मलिनसंवीताम् ततो मलिनसंवीताम् राक्षसीभिः समावृताम् राक्षसीभिः समावृताम् ततो मलिनसंवीताम् ततो मलिनसंवीताम् राक्षसीभिः समावृताम् राक्षसीभिः समावृताम् विमलं प्रांशुभावत्वात् उल्लिखन्तमिवाम्बरम् ततो मलिनसंवीताम् राक्षसीभिः समावृताम् उपवासकृशां दीनाम् उपवासकृशां दीनाम् निःश्वसन्तीं पुनः पुनः निःश्वसन्तीं पुनः पुनः उपवासकृशां दीनाम् उपवासकृशां दीनाम् निःश्वसन्तीं पुनः पुनः निःश्वसन्तीं पुनः पुनः ददर्श शुक्लपक्षादौ ददर्श शुक्लपक्षादौ चन्द्ररेखामिवामलाम् चन्द्ररेखामिवामलाम् ददर्श शुक्लपक्षादौ ददर्श शुक्लपक्षादौ चन्द्ररेखामिवामलाम् चन्द्ररेखामिवामलाम् उपवासकृशां दीनाम् निःश्वसन्तीं पुनः पुनः ददर्श शुक्लपक्षादौ चन्द्ररेखामिवामलाम् मन्दं प्रख्यायमानेन मन्दं प्रख्यायमानेन रूपेण रुचिरप्रभाम् रूपेण रुचिरप्रभाम् मन्दं प्रख्यायमानेन मन्दं प्रख्यायमानेन रूपेण रुचिरप्रभाम् रूपेण रुचिरप्रभाम् पिनद्धां धूमजालेन पिनद्धां धूमजालेन शिखामिव विभोवसोः शिखामिव विभावसोः पिनद्धां धूमजालेन पिनद्धां धूमजालेन शिखामिव विभावसोः शिखामिव विभावसोः मन्दं प्रख्यायमानेन रूपेण रुचिरप्रभाम् पिनद्धां धूमजालेन शिखामिव विभावसोः पीतेनैकेन संवीताम् पीतेनैकेन संवीताम् क्लिष्टेनोत्तमवाससा क्लिष्टेनोत्तमवाससा पीतेनैकेन संवीताम् पीतेनैकेन संवीताम् क्लिष्टेनोत्तमवाससा क्लिष्टेनोत्तमवाससा सपङ्कामनलङ्काराम् सपङ्कामनलङ्काराम् विपद्मामिव पद्मिनीम् विपद्मामिव पद्मिनीम् सपङ्कामनलङ्काराम् सपङ्कामनलङ्काराम् विपद्मामिव पद्मिनीम् विपद्मामिव पद्मिनीम्
पीतेनैकेन संवीताम् क्लिष्टेनोत्तमवाससा सपङ्कामनलङ्काराम् विपद्मामिव पद्मिनीम् व्रीडितां दुःखसन्तप्तां व्रीडिताम् दुःखसन्तप्ताम् परिम्लानां तपस्विनीं परिम्लानाम् तपस्विनीम् व्रीडितां दुःखसन्तप्तां व्रीडिताम् दुःखसन्तप्ताम् परिम्लानां तपस्विनीं परिम्लानाम् तपस्विनीम् ग्रहेणाङ्गारकेणेव ग्रहेणाङ्गारकेणेव पीडितामिव रोहिणीं पीडितामिव रोहिणीम् ग्रहेणाङ्गारकेणेव ग्रहेणाङ्गारकेणेव पीडितामिव रोहिणीं पीडितामिव रोहिणीम् व्रीडिताम् दुःखसन्तप्ताम् परिम्लानाम् तपस्विनीम् ग्रहेणाङ्गारकेणेव पीडितामिव रोहिणीम् अश्रुपूर्णमुखीं दीनाम् अश्रुपूर्णमुखीम् दीनाम् कृशाम् अनशनेन च वृषामनशनेन च अश्रुपूर्णमुखीं दीनाम् अश्रुपूर्णमुखीम् दीनाम् कृशाम् अनशनेन च वृषामनशनेन च शोकध्यानपरां दीनाम् शोकध्यानपराम् दीनाम् नित्यं दुःखपरायणाम् नित्यम् दुःखपरायणाम् शोकध्यानपरां दीनाम् शोकध्यानपराम् दीनाम् नित्यं दुःखपरायणाम् नित्यम् दुःखपरायणाम् अश्रुपूर्णमुखीम् दीनाम् कृशामनशनेन च शोकध्यानपराम् दीनाम् नित्यम् दुःखपरायणाम् प्रियं जनम् अपश्यन्तीं प्रियम् जनम् अपश्यन्तीम् पश्यन्तीं राक्षसीगणम् पश्यन्तीम् राक्षसीगणम् प्रियं जनम् अपश्यन्तीं प्रियम् जनम् अपश्यन्तीम् पश्यन्तीं राक्षसीगणम् पश्यन्तीम् राक्षसीगणम् स्वगणेन मृगीं हीनां स्वगणेन मृगीम् हीनाम् स्वगणाभिवृतामिव स्वगणाभिवृतामिव स्वगणेन मृगीं हीनां स्वगणेन मृगीम् हीनाम् स्वगणाभिवृतामिव स्वगणाभिवृतामिव प्रियम् जनमपश्यन्तीम् पश्यन्तीम् राक्षसीगणम् स्वगणेन मृगीम् हीनाम् स्वगणाभिवृतामिव नीलनागाभयावेण्या नीलनागाभयावेण्या जघनं गतयैकया जगनम् गदयैकया नीलनागाभयावेण्या नीलनागाभयावेण्या जघनं गतयैकया जगनम् गदयैकया नीलया नीरदापाये नीलया नीरदापाये वनराज्या महीमिव वनराज्या महीमिव नीलया नीरदापाये नीलया नीरदापाये वनराज्या महीमिव वनराज्या महीमिव नीलनागाभयावेण्या जगनम् गदयैकया नीलया नीरदापाये वनराज्या महीमिव सुखार्हां दुःखसन्तप्तां सुखार्हाम् दुःखसन्तप्ताम् व्यसनानामकोविदां व्यसनानामकोविदाम् सुखार्हां दुःखसन्तप्तां सुखार्हाम् दुःखसन्तप्ताम् व्यसनानामकोविदां व्यसनानामकोविदाम् तां समीक्ष विशालाक्षीं ताम् समीक्ष्य विशालाक्षी अधिकं मलिनां कृशाम् अधिकम् मलिनाम् कृशाम् तां समीक्ष विशालाक्षीं ताम् समीक्ष्य विशालाक्षी अधिकं मलिनां कृशाम् अधिकम् मलिनाम् कृशाम् सुगार्हाम् दुःखसन्तप्ताम् व्यसनानामकोविदाम् ताम् समीक्ष्य विशालाक्षीम् अधिकम् मलिनाम् कृशाम् तर्कयामास सीतेति तर्कयामास सीतेति कारणैरुपपादिभिः कारणैरुपपादिभिः तर्कयामास सीतेति तर्कयामास सीतेति कारणैरुपपादिभिः कारणैरुपपादिभिः
कारणैरुपपादिभिः क्रियमाणा तदा तेन क्रियमाणा तदा तेन रक्षसा कामरूपिणा रक्षसा कामरूपिणा क्रियमाणा तदा तेन क्रियमाणा तदा तेन रक्षसा कामरूपिणा रक्षसा कामरूपिणा तर्कयामास सीतेति कारणैरुपपादिभिः क्रियमाणा तदा तेन रक्षसा कामरूपिणा यथा रूपा हि दृष्टा वै यथा रूपा हि दृष्टा वै तथा रूपेयमङ्गना तथा रूपेयमङ्गना यथा रूपा हि दृष्टा वै यथा रूपा हि दृष्टा वै तथा रूपेयमङ्गना तथा रूपेयमङ्गना पूर्णचन्द्राननां शुभ्रूं पूर्णचन्द्राननां शुभ्रूं चारुवृत्तपयोधरां चारुवृत्तपयोधरां पूर्णचन्द्राननां शुभ्रूं पूर्णचन्द्राननां शुभ्रूं चारुवृत्तपयोधरां चारुवृत्तपयोधरां यथा रूपा हि दृष्टा वै तथा रूपेयमङ्गना पूर्णचन्द्राननां शुभ्रूं चारुवृत्तपयोधरां कुर्वतीं प्रभया देवीं कुर्वतीं प्रभया देवी सर्वावितिमिरादिशः सर्वाविधिमिरादिशः कुर्वतीं प्रभया देवीं कुर्वतीं प्रभया देवी सर्वावितिमिरादिशः सर्वाविधिमिरादिशः तां नीलकेशीं बिम्बोष्ठीं तां नीलकेशीं बिम्बोष्ठीं सुमध्यां सुप्रतिष्ठतां सुमध्यां सुप्रतिष्ठतां तां नीलकेशीं बिम्बोष्ठीं तां नीलकेशीं बिम्बोष्ठीं सुमध्यां सुप्रतिष्ठितां सुमध्यां सुप्रतिष्ठितां तां नीलकेशीं बिम्बोष्ठीं तां नीलकेशीं बिम्बोष्ठीं सुमध्यां सुप्रतिष्ठितां सुमध्यां सुप्रतिष्ठितां कुर्वती प्रभया देवी सर्वाविधिमिरादिशः तां नीलकेशीं बिम्बोष्ठीं सुमध्यां सुप्रतिष्ठितां सीतां पद्मपलाशाक्षीं सीतां पद्मपलाशाक्षीं मन्मथस्य रतिं यथा मन्मथस्य रतिं यथा सीतां पद्मपलाशाक्षीं सीतां पद्मपलाशाक्षीं मन्मथस्य रतिं यथा मन्मथस्य रतिं यथा इष्टां सर्वस्य जगतः इष्टां सर्वस्य जगतः पूर्णचन्द्रप्रभामिव पूर्णचन्द्रप्रभामिव इष्टां सर्वस्य जगतः इष्टां सर्वस्य जगतः पूर्णचन्द्रप्रभामिव पूर्णचन्द्रप्रभामिव सीतां पद्मपलाशाक्षीं मन्मथस्य रतिं यथा इष्टां सर्वस्य जगतः पूर्णचन्द्रप्रभामिव श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः जानकीकान्तस्मरणं जय जय राम राम